गोविंदा उषाछाया पत्नी सौज्ञान में सूर्यनारायण स्वामिने नमः। पूर्वद्वारे द्वारश्री नमः मणिकाय नमः सन्ध्याय नमः इमं प्रदन्दयामि पश्चात् दध्यातु पश्चात् दध्यातु तदनन्तरं विसर्जनं कुर्यातु श्रेष्ठे स्थानं गच्छति यथास्थानं प्रवेशयामि। पूर्वद्वारे भारश्री नमः जयाय नमः जयाय नमः भगवान् विसर्जनं कुर्यातु वृन्दरामि पश्चात् जलं दध्यातु जलं श्रेष्ठे स्थानं गच्छति यथास्थानं प्रवेशयामि। शोभनकाले आगमनाय आपो जयधातनः तो वै नारायणयत प्रजासृजेयेति मनो जायते नारायणेन्द्रियाणि निराहं धारिणी नारायणान्द्रो जायते नारायणारुद्रो जायते नारायण प्रजापतयः प्रजायन्ते नारायणाद्वादशादित्या रुद्रावसवः सर्वाणि छन्दागि नारायणादेव समुत्पत्ते नारायणे प्रलीयन्ते नारायणे प्रलीयन्ते। ॐ अधनित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः चक्रश्च नारायणः पृथिव्यौ च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधसायणः बहिश्चायणः सर्वं यस्य भव्यं निष्कलङ्को निर्विकल्पो निराख्यातशुद्धएको नारायणः नास्ति कश्चित्
नम इति पश्चात् ओमित्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षरम् एतद्वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनपभ्रुवः सर्वमायुरेति विन्धते प्राजापत्यनु राजस्पोषं गौभद्यम् ततो मृगत्वमश्रुतमिति एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकार इति तानेकधा सर्वफलदे ददोमिति यमुक्तामुच्यते योगी जन्मसंसारात् ॐ नमो नारायणायेति मन्त्रभाषकः वैकुण्ठभुवनलोकं गमिष्यति हरिदम्बरं पुण्डरीकं विज्ञानगणनं तस्मादधिधावमार्थं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणं कारणरूपमकार परब्रह्मो रातरधीयानो रात्रिकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति माध्यन्दिनमादित्यभिमुखो विहानः पञ्चपातकोपपातकात् प्रमुच्यते सर्ववेदपारायणमुने नारायणयुध्यमवाप्नोति श्रीमन्नारायणसायुध्यमवाप्नोति एवं वेद इत्युपनिषदत् सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषे ॐ शान्ति शान्ति शान्तिः చక్రం సరసధారయేత్ మనకి దగ్గరగా ఉంటుంది ఇక్కడ వెనక్కి వెళ్ళండి. గోవింద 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 ఇలా రండి ఇలా రండి ఎత్ర యోగీశ్వర కృష్ణ ఎత్ర వార్ధోధనుత్తర సకల కళ్యాణం భాజనం ఎత్ర జాయతే పురుషస్తమజన్నిత్యం ప్రజామి శరణం హరం సర్వదా సర్వకార్యేషు నాస్తి దేశావమంగళం. బోలో సుదర్శన భగవాన్ కి జై. ఎత్ర యోగీశ్వర కృష్ణ ఎత్ర వార్ధోధనుత్తర సకల కళ్యాణం భాజనం ఎత్ర జాయతే పురుషస్తమజన్నిత్యం ప్రజామి శరణం హరం సర్వదా సర్వకార్యేషు నాస్తి దేశావమంగళం. బోలో సుదర్శన భగవాన్ కి జై. शब्दराजाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमान् प्रचोदयात् स्वाहा. ओम प्रह्लादाय स्वाहा. ओम नारदाय स्वाहा. ओम पराशराय स्वाहा. ओम पुंडरीकाय स्वाहा. ओम व्यासाय स्वाहा. ओम अम्बरीषाय स्वाहा. ओम सुगाय स्वाहा. ओम सौनकाय स्वाहा. ओम भीष्माय
वामनाय स्वाहा ओम दालुभ्याग स्वाहा ओम रूपांगदाय स्वाहा ओम अर्जुनाय स्वाहा ओम वसिष्ठाय स्वाहा ओम वरुणे स्वाहा ओम विभीषणाय स्वाहा तथा द्वाराधिष्ठानदेवता होमं करिष्ये ओम छण्डाय स्वाहा ओम प्रचण्डाय स्वाहा ओम भद्राय स्वाहा ओम सुभद्राय स्वाहा ओम जयाय स्वाहा ओम विजयाय स्वाहा ओम धात्रे स्वाहा ओम धात्रे स्वाहा ओम मणिकाय स्वाहा ओम सन्ध्याय स्वाहा ओम श्रीभूताय स्वाहा ओम महाबलाय स्वाहा अतिदिक्पालकदेवता होमं करिष्ये ओम ब्रह्मणे स्वाहा ओम इंद्राय स्वाहा ओम अग्नये स्वाहा ओम यमाय स्वाहा ओम निरुद्धये स्वाहा ओम वरुणाय स्वाहा ओम वायवे स्वाहा ओम कुबेराय स्वाहा ओम ईशानाय स्वाहा अथ विमानपालकदेवता होमं करिष्ये ओम क्षत्राय स्वाहा ओम मित्राय स्वाहा ओम पक्षाय स्वाहा ओम विपक्षाय स्वाहा अथ वास्तु होमं करिष्ये ओम वास्तु ओष्पदे प्रदयानि यस्मान् सावेषु अनमिव भवानः यत्ते महे प्रतन्नो यशस्वन्नः यजस्पदे दुञ्जलस्पदे स्वाहा वास्तु ओष्पदे शक्मया सकं ददाते दक्षिण हिरण्मया आगातुमत्या आवाक्षमते योग्यवर्णो यजम्पातस्तस्य भिस्वानः स्वाहा अमीवाः वास्तु ओष्पदे विश्वारूपाण्यां विसन्नसखासि देवयेदन स्वाहा ओम ईशानाय स्वाहा ओम पर्जन्याय स्वाहा ओम जयन्ताय स्वाहा ओम